शरीरं स्वरूपं तथा बाकलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं गुरोरङ्घ्रिपद्मे मनस्येन लग्नं गुरोरङ्घ्रिपद्मे मनस्येन लग्नं ततः किं कलत्रं धनं कोत्र पौत्रादि सर्वं गृहं बान्धवा सर्वमेतदि जातं गुरोरङ्घ्रिपद्मे मनस्येन लग्नं गुरोरङ्घ्रिपद्मे मनस्येन लग्नं ततः किं षडाङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं ततः किं सुमान्यः स्वदेशे सुधन्यः सदाचारवृत्ते सुमत्तो न चान्यः गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं ततः किं क्षमामण्डले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं ततः किं यशो मे गतं दिक्षु दानप्रताप जगत् वास्तु सर्वं करेयत् प्रसाद गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं
ततः किम् ततः किम् ततः किम् न भोगो न योगो न बाबाजिराजो न कांता मुखे नैव वित्ते सुचित्तं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं ततः किं ततः किं ततः किं ततः किम् वासोऽस्य गेहे न कार्ये न देहे मनो वा तते मे तु नर्गे गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं ततः किम् ततः किम् ततः किम् ततः किम् अनर्घ्याणि रत्नानि मुक्तानि सम्यक् समालिङ्गिता कामिनी यामिनीषु गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं गुरोरङ्घ्रिपद्मे मनस्तेन लग्नं ततः किं ततः किं ततः किं ततः किम् कम यः पठति पुण्यदेहि यतिर्भूपति ब्रह्मचारी च गेहि लभेत वाञ्छितार्थं पदं ब्रह्मसंज्ञं लभेत वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरे कवाके मनो यस्य लग्नं गुरोरे कवाके मनो यस्य लग्नं मनो यस्य लग्नं मनो यस्य लग्नं इति श्रीमत्शङ्कराचार्य विरचितं श्रीगुरुवाष्टकं सम्पूर्णम्।